तो संगवारी हो, आज धर्मू भाई के गृहस्थ जीवन के पहला दिन है। तो पहला दिन जो रथे ना ओला हमेशा जो है भगवान के नाम के साथ, घर के पूजा के साथ स्टार्ट करना चाहिए। तो आज जो है भाभी के गृह प्रवेश और घर में पूजा है, तो ओकरे तैयारी हमन करत हन। बड़ी माँ जो है इलायची कूटत हस का बड़ी माँ? लौंग इलायची कूटत है। मम्मा भी एती बर का करत हस मम्मा? ये प्रसाद ला हमेशा था सब। प्रसाद ला हमेशा थे, इलायची वाली भुंजा के प्रसाद है। चल खमेश मम्मा। पश्चिमी वदरा है सब ये मन है। एती बर पंचामड़ी भी रेडी हो गए और प्रसाद भी रेडी हो गए। का सब्जी बनत बुआ? बरा कढ़ी जमत तीसे लगा मन जानबूझ के मन मारे अकन बरा बना देथो का वो कढ़ी बनाना है की के। अमिताभ बच्चन और धर्मेंद्र एक तो पिक्चर में रिस गब्बर वाला, का नाम रिस होकर शोले बना थे। वो एक तरफ पूड़ी उड़ी बेलाई चला थे। सरस्वती दीदी बुआ और हमारे यहाँ देवी जी है, देख लेते हैं। हाँ देखा था। आज जी तैयारी हो गए सब? बुलाया जाए दूल्हा दुल्हन ला। तुहर मन के पूड़ी नहीं बने हो अभी तक ले। ओम केशवे नमः, ओम नारायणभ्यो नमः, ओम महाभुवे नमः। ओम स्वस्ति नंजो स्वाहा, स्वस्ति न पूषा विश्वेदा, स्वस्ति न तत्तु हरिष्णेमि, स्वस्ति नो बृहस्पति वक्रतुंड महाकाय कोटि सूर्य देवता पुरुषम काभ्यो नमः। कल्पे अष्टयुगे कलयुगे कलियुगे जम्बूद्वीपे भारतवर्षे भरतखंडे आर्यवतांके अमुक क्षेत्रे छत्तीसगढ़ क्षेत्रे दुर्गमंडले चंगोरी ग्रामे बौद्धाकाल वर्तमान यथा नाम सम्मत 2081 नाम सम्मत अमुक शाखा 1946 शाखा अमुक ऋतु बसंत ऋतु अमुक नक्षत्र उग्र नक्षत्र अमुक मासे फागुन मास अमुक पक्षे शुक्ल पक्ष अमुक तिथौ नम्मी तिथौ अमुक वासरे शनिवार वास अमुक गोत्र नाम गोत्र आपको का गोत्र? हाँ, आपको नाम धर्मेंद्र कुमार देशमुख यजमानी से अमुक कर्म गौरी गणेश पूजन, नवग्रह पूजन, कलशा पूजन, तोरण पूजन, गृह प्रवेश पूजन, श्री सत्यनारायण पूजन, संकल्प। गंगा सिंधु सरस्वती चा यमुना गोदावरी नर्मदा सिंधु कावेरी सरयू तमनावती वेदिका क्षिप्रा वेदवती महासुर नदी ख्याता गया गंडके पंचामृत तन्तो विभक्तं त्रिगुणं देवतामयम् उपवितं मया दत्तं ग्रहण परमेश्वरं श्री सत्यनारायणं यज्ञोपवीतं समार्पयाम्यहं। श्री खण्डं कन्दं दुग्धं गन्धार्धं पुण्योहं लेपं श्री खण्डं कन्दं दुग्धं गन्धार्धं पुण्योहं लेपं तुतेषां व्यां तन्वनं समार्पयामि। आप गुलाल कुमकुम है सब ऐसे पका दो, ऐसे करके श्री हाँ अवीरं चावरं च चोवकनुमेव च सिन्दूरं सौभगं सौभाग्यं सुखवदं मुकुटं सुन्दरं समार्पयाम्यहं। कुङ्कुमं कामनाभ्यं कामकामर्थं कुसुमं समार्पयाम्यहं। आख्यासुचेष्टं सुमुक्तं सुगोविताः मया निवृत्तं भक्तं ग्रामकुशोत्नां समार्पयाम्यहं। माल्यादि सुगन्धं माल्यानि पुष्पाणि पुष्पं समर्पयामि। नानासुगन्धं पुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलि मानदित्योगानां पुष्पाञ्जलि समर्पयामि। आग्राहे सर्वदेवानां पुष्पाणां मृगां पुष्पं समर्पयामि। वनस्पतिं रसोद्भूतो गन्धाद्भोगविस्मः आग्राहे सर्वदेवानां पुष्पाणां धूपं समर्पयाम्यहम्। कामालिवल्लभे नमस्तुते। खण्डन समर्पयाम्यहं। खण्डन खण्डन बुद्धं गङ्गाद्यं चेष्टां समर्पयाम्यहम्। आख्यासु श्रेष्ठं कुङ्कुमुक्तं सुगोपिताः मया निवृत्तं भक्तं गां समर्पयामि। यथा कालो भवानिका पुष्पांजलि मानदत्तोगानां पुष्पांजलि समर्पयामि। आग्राहे सर्वदेवानां पुष्पाणां परमानन्द सौभाग्यं परिफलं ग्रन्थे ज्ञान परमाबन्धं कृत्याय परमेश्वरीयं नाङ्गमुङ्गं धूपं चन्दनाभिषुकुङ्कुमिदं मया भक्तं महादेवी यशां समर्पयामि। गंगा सिंधु सरस्वती च यमुना गोदावरी नर्मदा सिंधु कावेरी सरयू तनया चमनावती वेदिका क्षिप्रा वेदवती महासुर नदी साता गया गंडके पूर्णा पूर्णदेव समुद्रे कुर्यात् सदा मंगलम। बोलो श्री कृष्ण भगवान की। श्री खण्डन खण्डन दिव्यं गन्धाभ्यं चिन्नोहं लेपं सुशेषगोविदाः मया निवेदनं भक्तं समर्पयामि। कल्याणं शत्रु बुद्धिविनाशं च दीपज्योति नमस्तुते। माता लीलावती ने कलावती कन्या से प्रेम पूर्वक पूछा, पुत्री, क्यों आज तक तू कहाँ गई थी? तुम्हारे मन में क्या विचार है? कन्या ने तुरंत माता से कहा, माँ, मैंने एक ब्राह्मण के घर में मनोरथ प्रदान करने वाला श्री सत्यनारायण भगवान का पूजा है। भगवान श्री सत्यनारायण ने यहाँ दान के साथ धन और धान्य से भरी इस नौका का अपहरण कर लिया गया है। सौभाग्यं कोल्कं मुकुटं समर्पयामि। नीचे आकाशश्रेष्ठं मुक्तं सुलोभितः मया विवेकं माल्यादिनी सुगन्धनी माल्यात् अभिमुखो वयस्यानि पुष्पाणि पुष्पं चन्दोयां नाम धूपं समर्पयामि। नमस्ते। दुर्गाय स्वाहा, ब्राह्मणे स्वाहा, सोमाय स्वाहा, कृष्णाय स्वाहा, इंद्राणाय स्वाहा, अग्नाय स्वाहा, धात्रे स्वाहा, मित्राय स्वाहा, यामाय स्वाहा, वरुणाय स्वाहा, सूर्याय स्वाहा, भागाय स्वाहा, युवस्ते स्वाहा, स्वाहा। अधुभाय स्वाहा। समीराय स्वाहा, जगत्सनाय स्वाहा, महाविष्णु नमाय स्वाहा, लक्ष्मी नारायण भ्यो नमाय स्वाहा, रंगोली ग्राम के सभी देवी देवताएं भ्यो नमाय स्वाहा। आपकी तैयारी करो। पूजा भी लगभग कंप्लीट हो गए भैया। अब आरती चालू होने वाला है, तो चलो सम्मिलित होता हूँ सबको आरती में। तो संगवारी हो हमार बीच आए हमार राजा भाई और कौशल भाई है बिरेजर से, हमार बहुत अच्छा मित्र है। शादी में दुनिया पैसे, लेकिन शादी के बाद जो मिले है काबर राजा के खुद के शादी रही से और वो अगर प्रिय मित्र है तो समझ सकते हो कि कार नहीं आई हुई। तो अभी मुलाकात करे बर आए रज्जू भाई से। तो राजा सगाई रही से वो दिन एक बारात रही से, तो राजा दिन मोर गौर बैठ गया ना तो मैं नहीं जा पाए रहे। तो राजा भाई भी गृहस्थ जीवन में पहुंच चुके हो।